ओम श्री महागणाधिपतये नमः। श्री गुरुभ्यो नमः। श्री मात्रे नमः। श्री गणेश हृदयम्। ओम श्री लंबोदराय नमो नमः। प्रथम पूजलंदुकोने श्री गणेश हृदय स्तोत्रं एंत उत्तममैंदि। दीनिनि भक्तितो पठिंचिन लेदा विन्न तलपेट्टिन कार्यालयंलो विघ्नालु उंडवु। भक्तिकि लोटु उंडदु। भक्तिकि संदेहं लेदु। సకల కోరికలు తీర్చే ఆ స్వామి మనల్ని అనుగ్రహిస్తాడని పెద్దలు చెప్తారు। శుభమస్తు। మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్లయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి। నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను। వాటిని విని భగవంతుని కృపకు పాత్రలు కండి। వివిధ రకాల ప్రయోజనాలను పొందండి। థ్యాంక్ యూ। శ్రీ గణేష హృదయం। శివవాచ गणेश हृदयं वक्षे सर्वसिद्धि प्रदायकं साधकाय महाभागाः शीघ्रेण शान्तिदं परम्। अस्य श्री गणेश हृदय स्तोत्र मंत्रस्य शंभुर्ऋषिः नानाविधानि छन्दांसि श्रीमत्स्वानन्देशो गणेशो देवता गमिति बीजं नानात्मिका शक्तिः नादः कीलकम् श्री गणपति प्रीत्यर्थम् अभीष्ट सिद्ध्यर्थम् जपे विनियोगः गां गीमिति न्यासः ध्यानम् सिन्दूराभं त्रिनेत्रं पृदुतर जटरं रक्तवस्त्रावृतं तं पाशं चैवांकुशं वैरदनमभयदं पाणिभिः सन्ददानं सिद्ध्या बुद्ध्या च श्लिष्टं गजवदनमहं चिन्तये एकदन्तम् नानाभूषाभिरामं निजजनसुखदं नाभिशेषं गणेशं ओं गणेशमेकदन्तं च चिन्तामणिं विनायकं ढुंडिराजं मयूरेशं लंबोदरं गजाननं हेरंबं वक्रतुंडं च ज्येष्ठराजं निजस्थितं आशापूरं तु वरदं विकटं धरणीधरं सिद्धिबुद्धिपतिं वंदे ब्रह्मणस्पतिसंज्ञितं मांगल्येशं सर्वपूज्यं विघ्नानां नायकं परं। एकविंशतिनामानि गणेशस्य महात्मनः अर्थेन संयूतान्येव हृदयं परिकीर्तितं गकाररूपं विविधं चराचरं नकारगं ब्रह्म तथा परात्परं तयोस्थितास्तस्य गणा प्रकीर्तिता गणेशमेकं प्रणमाम्यहं परं। मायास्वरूपं तु सदैकवाचकं दन्तः परो मायिकरूपधारकः योगे तयोरेकरदं सुमानिनी धीस्तं नतोहं जनभक्तिलालसं चित्तप्रकाशं विविधेषु संस्थं लेपावलेपादिविवर्जितं च भोगैर्विहीनं त्वदभोगकारकम् चिंतामणिं तं प्रणमामि नित्यं विनायकं नायकवर्जितं प्रिये विशेषतो नायकमीश्वरात्मानां निरंकुशं तं प्रणमामि सर्वदं सदात्मकं भावयुतेन चेतसा वेदाः पुराणानि महेश्वरादिकाः शास्त्राणि योगीश्वरदेवमानवाः नागासुरा ब्रह्मगणाश्च जन्तवो ढुंडंति वंदे त्वदुंडिराजकं मायार्थवाचो मयूर प्रभावो नानाभ्रमार्थं प्रकरोति तेना तस्मान् मयूरेश मधो वदन्ति नमामि मायापति मासमन्तात् यश्चोदराद् विश्वमिदं प्रसूतं ब्रह्माणि त्वज्जठरे स्थितानि अनन्त्यरूपं जठरं हि यस्य लंबोदरं तं प्रणतोस्मि नित्यं जगद्गलाधो गणनायकस्य गजात्मकं ब्रह्म शिरः परेशं तयोश्च योगे प्रवदन्ति सर्वे गजाननं तं प्रणमामि नित्यं दीनार्थवाच्य स्वतहे जगच्च ब्रह्मार्थवाच्यो निगमेशुरम्बः तत्पालकत्वाच्च तयो प्रयोगे हेरम्बमेकं प्रणमामि नित्यं विश्वात्मकं यस्य शरीरमेकं तस्माच्च वक्त्रं परमात्मरूपं तुंडं तदेवं हितयो प्रयोगे तं वक्रतुंडं प्रणमामि नित्यं
माता पितायं जगतां परेशां तस्यापि माता जनकादिकं न श्रेष्ठं वदन्ति निगमापरेशं तं ज्येष्ठराजं प्रणमामि नित्यं नानाचतुस्थं विविधात्मकेन संयोगरूपेण निजस्वरूपं पूर्यस्य सापूर्णसमाधिरूपा स्वानन्दनाथं प्रणमामि चातः मनोरथान् पूरयति ह गंगे चराचराणां जगतां परेशां अतो गणेशं प्रवदन्ति चाशा प्रपूरकं तं प्रणमामि नित्यं परैः समस्थापितमेव सर्वं विश्वं तथा ब्रह्मा विहारिणा च अतः परं विप्रमुखा वदन्ति वरप्रदं तं वरदं नतोऽस्मि मायामयं सर्वमिदं विभाति मिथ्यास्वरूपं भ्रमदायकं च तस्मात् परं ब्रह्म वदन्ति सत्यं एनं परेशं विकटं नमामि चित्तस्य प्रोक्ता मुनिभिः पृथिव्यो नानाविधा योगिभिरेव गङ्गे तासां सदा धारक एष वन्दे चाहं हि धरणी धर्मादिभूतम् विश्वात्मिका ब्रह्ममयी बुद्धिः तस्या विमोहप्रदिका च सिद्धिः ताभ्यां सदा खेलति योगनाथः तं सिद्धिबुद्धीशमथो नमामि असत्यसत्साम्यतुरीयनैज गनिवृत्तिब्रह्माणि विरच्य खेलकः सदा स्वयं योगमयेन भाति तमानतोऽहं त्वद्ब्रह्मणस्पतिम् अमङ्गलं विश्वमिदं सहात्मभिः अयोगसंयोगयुतं प्रणश्वरं ततः परं मङ्गलरूपधारकं नमामि माङ्गल्यपतिं सुशान्तिदं सर्वत्र मान्यं सकलावभासकं सुज्ञै सुबादावशुभादिपूजितं पूज्यं न तस्मान्निगमादिसम्मतं तं सर्वपूज्यं प्रणतोऽस्मि नित्यम् भुक्तिं च मुक्तिं च ददाति तुष्टो यो विघ्नः भक्तिप्रियो निजेभ्यः भक्त्या विहीनाय ददाति विघ्नान् तं विघ्नराजं प्रणमामि नित्यं नामार्थयुक्तं कथितं प्रियेते विघ्नेश्वरस्यैव परं रहस्यं सप्तत्रिनाम्नां हृदयं नरो यो ज्ञात्वा परं ब्रह्ममयो भवेदिह इति श्रीमुद्गलपुराणे गणेशहृदयस्तोत्रम् यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव लम्बोदर नमोऽस्तु ते सर्वं श्रीशिवार्पणमस्तु।